हरिः ॐ। असित उवाच जगद्गुरो नमस्तुभ्यं शिवाय शिवदाय च योगीन्द्राणां च योगीन्द्र गुरूणां गुरवे नमः। मृत्योर्मृत्युस्वरूपेण मृत्युसंसारखण्डनम् मृत्योरीशमृत्युबीज मृत्युञ्जय नमोऽस्तु ते। कालरूपं कलयतां कालकालेश कारण कालादतीतकालस्थ कालकाल नमोऽस्तु ते। गुणातीतगुणाधार गुणबीजगुणात्मक गुणीशगुणिनां बीज गुणिनां गुरवे नमः। ब्रह्मस्वरूप ब्रह्मज्ञ ब्रह्मभावे च तत्पर ब्रह्मबीजस्वरूपेण ब्रह्मबीज नमोऽस्तु ते। इति स्तुत्वा शिवं नत्वा पुरस्तस्थौ मुनीश्वरः दीनवत्साश्रुनेत्रश्च पुलकाञ्चितविग्रहः। असितेन कृतं स्तोत्रं भक्तियुक्तश्च यः पठेत् वर्षमेकं हविष्याशि शङ्करस्य महात्मनः। स लभेत् वैष्णवं पुत्रं ज्ञानिनं चिरजीविनं भवेद्धनाढ्यो दुःखी च मूको भवति पण्डितः। अभार्यो लभते भार्यां सुशीलां च पतिव्रताम् इहलोके सुखं भुक्त्वा यात्यन्ते शिवसन्निधिम्। इदं स्तोत्रं पुरा दत्तं ब्रह्मणा च प्रचेतसे प्रचेतसा स्वपुत्राय असिताय च मुत्तमम्। इति श्रीब्रह्मवैवर्ते महापुराणे श्रीकृष्णजन्मखण्डे असितकृतशिवस्तोत्रम् सम्पूर्णम्।